श्रीगुरुभ्यो नमः। इतः पूर्वं स्थानिवद्भावविषये निर्दिश्यमानस्य इति परिभाषायाः प्रवृत्तौ भाष्य असङ्गतिः इत्युक्तम्। स्थानिवद्भावविषये कुत्र त्रि इत्यस्य स्थाने तिसृ इति आदेशः। तत्र तिसृ इत्यत्र स्थानिवद्भावेन त्रित्वम् आदाय तत्र निर्दिश्यमानस्य आदेशाः भवन्ति इति यदि प्रवर्तते तदानीं यद्यपि निर्दिश्यमानस्य आदेशाः भवन्ति इति तत्परिभाषारीत्या किं कश्चन वदेत्, यः निर्दिश्यते तस्य एव स्थाने आदेशः भवति। इदानीं तावत् तिसृ इत्येव अस्ति, त्रि इति तावत् नास्ति इति कृत्वा स्थानिवद्भावेन यद्यपि तिसृ इत्यत्र त्रित्वम् अस्ति तथापि तस्य त्रित्वस्य निर्दिश्यमानत्वं नास्ति इति कारणात् निर्दिश्यमानस्य एव स्थाने आदेशाः भवन्ति। निर्दिश्यमानः कः? त्रि इत्येव। लक्ष्ये तावत् त्रि नास्ति इति कृत्वा तस्मादेव कारणात् सः किं कर्तुं शक्नोति? त्रयादेशः न भवति इति कर्तुं वक्तुं शक्नोति। परन्तु तथा न उक्तवान्। सकृद्गति इति परिभाषा संचारेण सः उक्तवान्। अतः अयं विषयः ज्ञेयः। अन्यदपि वदति येरुः इत्यादौ स्थानषष्ठी निर्देशात् तदन्तपरतया पठितवाक्यस्यैव समुदायादेशपरत्वेन आदेशग्रहणसामर्थ्यात् तस्य स्थानिवत् सूत्रे ग्रहणेन न दोषः। यदि स्थानिवदादेशो नल्विधौ इति सूत्रविहित स्थानिवद्भावः साक्षात् अष्टाध्यायी बोधित स्थान्यादेशयोः मध्ये एव भवति, आनुमानिक स्थान्यादेशयोः मध्ये न भवति इति स्वीक्रियते, तर्हि येरुः इत्यत्र क्लेशः इति वदति। येरुः इति लोडादेशानाम् इकारस्य उकारादेशः भवति। इदानीं पचतु पचतात् पचतां पचन्तु इति विद्यते। तत्र पचति इति विद्यते। अयं तिप् तावत् लोट् लकारस्य स्थाने प्रवृत्तः आदेशः, अतः लोडादेशः। पचति इति लोडादेशः। लोडादेशः कः? ति इति। येः इति इकारः निर्दिश्यते, षष्ठी एकवचनं। तर्हि येः इकारस्य स्थाने उः उकारः आदेशः भवति। अयमर्थः लोट् लकारः तस्य आदेशः, तस्य आदेशस्य अवयवः यः इकारः, तस्य इकारस्य स्थाने उकारः। तर्हि भवति इत्यत्र ति इत्यस्य स्थाने उ, केवलम् इ इत्यस्य स्थाने उ, भवतु इति रूपं सिद्ध्यति। पचतु इति रूपं, पचन्तु इति रूपम्, एतत् सर्वं सिद्ध्यति। इदानीं कः प्रश्नः? सूत्ररीत्या यदि पश्यामः, येः इति केवलम् इकारः निर्दिष्टः, उः इति उकारः निर्दिष्टः, एवञ्च इकार उकारयोः मध्ये एव श्रौतः अष्टाध्यायी बोधितः श्रौतः वास्तविकः स्थान्यादेशभावः। केवलम् इकार उकारयोः एव। तर्हि पचतु इति पदं विद्यते किल, पचतु अथवा भवतु इति। एतत् सर्वम् अस्माभिः किम् उच्यते? पचतु इति तिङन्तं। पचतु इति तिङन्तम् इति कारणात् सुप्तिङन्तं पदम् इति पदसंज्ञा विद्यते। पदसंज्ञा विद्यते इति कारणात् पचतु इति प्रयोक्तुं प्रयोग अर्हता अस्ति इति वयं वदामः। कश्चन पृच्छति, भोः इदानीं पचतु इत्यत्र ति एव तिङ् प्रत्ययः। ति इत्युक्ते तकार इकारो मिलित्वा एव तिङ् प्रत्ययत्वं विद्यते।
तिङ्त्वं कुत्र विद्यते? केवल तकारे अपि नास्ति, केवल इकारे अपि नास्ति, मिलित्वा एव अस्ति। एवञ्च पचति इत्यवस्थायां ति इति तिङन्तं, ति इति तिङ् प्रत्ययः, पचति इति तिङन्तम्, अतः सम्पूर्णस्य पचति इत्यस्य पदसंज्ञा तत्सर्वं साधु। अत्र तावत् पचतु इत्यत्र ति इति विद्यते किल, ति एव तिङ्, तत्र एकदेशः एव इकारः। केवल इकारे तिङ्त्वं नास्ति, तिङ् प्रत्ययत्वं नास्ति। तत्र केवल इकारस्य स्थाने उकारः आदेशत्वेन आगतः। वस्तुतः पचति इति यदि इकारः श्रूयते तर्हि तत्र क्लेशः नास्ति, विचारः नास्ति। इकारस्य स्थाने यदि उकारः आगच्छति, इदानीं पचतु इति लोकप्रयोगः। त्वया किम् उक्तं? पदं नाम तिङन्तं भवेत् इति। इदानीं पचतु इत्यत्र उकारान्तं विद्यते, सः उकारः तिङ् प्रत्ययः नास्ति। स्थानिवद्भावेन तस्य उकारस्य तिङ्त्वं भवति इति चेत् न, तिङ्त्वं तावत् समुदायनिष्ठं। तिङ्त्वं किं निष्ठम् इत्युक्ते तकार इकारयोः उभयोः अपि मिलित्वा तिङ्त्वं विद्यते। तादृशतिङ्त्वं सम्पूर्ण आदेशे एव अन्यत्र भवितुमर्हति। इदानीम् अस्मिन् उदाहरणे तावत् केवलं विकारस्य स्थाने उकारः आगतः, तर्हि पचतु इत्यत्र उकारे तिङ्त्वं नास्ति, तर्हि तिङन्तत्वं नास्ति सम्पूर्णस्य, तर्हि पदसंज्ञा न भवति किल इति पृच्छति। तर्हि वास्तविकस्थान्यादेशभावः कयोः इत्युक्ते इकार उकारयोः एव। इदानीम् एतादृशदोषः आगतः, एतादृशप्रश्नः, तिङन्तत्वं नास्ति इति प्रश्नः आगतः इति कृत्वा अनुमानं कुर्वन्ति एते। येरुः इति सूत्रस्य इकारस्य स्थाने उकारः इति न अर्थः, इकारान्तस्य स्थाने उकारान्तः इत्यर्थः। लोड् आदेशस्य इकारान्तस्य लोट्लकारस्य आदेशः कः? तिप् इति ति। सः कथं विद्यते? इकारान्तः विद्यते। इकारान्तस्य स्थाने उकारान्तः आदेशः इत्युक्ते ति इत्यस्य स्थाने तु इति आदेशः भवति। अनुमानेन एवं कल्प्यते। तर्हि ति इति स्थाने तु इति आदेशः, ति इति कल्पितस्थाने तु इति कल्पितः आदेशः, कल्पितस्थान्यादेशयोः मध्ये स्थानिवद्भावेन तत्र ति इत्यत्र यत् तिङ्त्वं विद्यते, तादृशतिङ्त्वं तु इत्यत्रापि सङ्क्रमते इति कारणात् पचतु इत्यत्र तिङन्तत्वं विद्यते इति कारणात् पदत्वं भवति, प्रयोगार्हता भवति इति समाधानं दत्तम्। अत्र सः पृच्छति, इतः पूर्वं त्वया किम् उक्तं? स्थानिवद्भावः, स्थानिवदादेशो नल्विधौ इति। स्थानिवद्भावः कदा भवति इत्युक्ते साक्षात् अष्टाध्यायी बोधित आदेशयोः मध्ये एव इति उक्तं किल। इदानीं साक्षात् अष्टाध्यायी बोधित स्थान्यादेशभावः कयोर्मध्ये इति पृष्टे इकार उकारयोः मध्ये एव। इकारः एव स्थाने, उकारः एव आदेशः। इकारान्तः तावत् कल्पितः स्थाने, उकारान्तः तावत् कल्पितः आदेशः। ति तु इति अनयोः मध्ये स्थानिवद्भावः न भवति इति त्वया उक्तं। तर्हि एवं कल्पने कृते अपि तु इत्यत्र तिङ्त्वं न भवति। भक्षितेऽपि लशुने नशान्तो व्याधिः इतिवत् इदानीं स्थानिवद्भावः न भवति। तर्हि पचतु इति तावत् तिङन्तं न भवति, पदसंज्ञा न भवति, प्रयोग अर्हता न भवति किल इति पृच्छति। तदर्थम् अन्यत् किञ्चित् वदति। येरुः इत्यादौ स्थानषष्ठीनिर्देशात् तत्र अन्यत् समाधानं, तत्र एकं गमकं विद्यते, एकः उपायः विद्यते। पश्यतु, तत्र येः इति तावत् किम् अस्ति? येः इति षष्ठी विभक्तिः अस्ति। सा षष्ठी तावत् बहुविधा विद्यते। अत्र सा षष्ठी तावत् स्थानषष्ठी। स्थानषष्ठी इत्युक्ते षष्ठ्याः एव स्थान इति अर्थः। अत एव पश्यन्तु, इको यनचि इत्यत्र इकः इति षष्ठी विभक्तिः अस्ति। वयं कथम् अर्थं कुर्मः? इक् स्थाने इति अर्थं कुर्मः।
अस्य तावत् स्थानषष्ठी इति नाम। एतदेव षष्ठी स्थाने योगा इत्युक्तम्। अथवा एवं चिन्तयन्तु, यत्र स्थानषष्ठी विद्यते तत्र स्थाने इति पदं तावत् आगच्छति इति सुलभतया ज्ञातुं शक्नुमः। स्थानषष्ठीनिर्देशात् एवञ्च तत्र स्थानषष्ठी विद्यते, तदन्तपरतया पठितवाक्यस्यैव। एवञ्च तदन्तपरतया पठितं वाक्यं नाम किम् इत्युक्ते इकारान्तम्। एवञ्च इकारस्य स्थाने इत्युक्ते इकारान्तस्य स्थाने इत्यर्थः। स्थानषष्ठीनिर्देशात् तदन्तपरतया पठितवाक्यस्यैव इत्युक्ते इकारान्तस्य उः वाक्यस्यैव समुदाय आदेशपरत्वेन, तर्हि तदनन्तरम् उकारान्तः आदेशः आदेशग्रहणसामर्थ्यात् तस्य स्थानिवत् सूत्रे ग्रहणेन न दोषः। अयम् अभिप्रायः। अनुभोः तत्र षष्ठी तावत् स्थानषष्ठी विद्यते, स्वतः एव षष्ठी विद्यते। अन्यत्र यदि वक्तव्यं इतृ कारयितृ इति उक्तं किल, तत्र पश्यतु, तत्र स्थानषष्ठी नास्ति, तत्र आगमः। तत्र आर्धधातुकस्य इड्वलादेः इति तावत् आर्धधातुकस्य इति षष्ठी विद्यते। सा षष्ठी तावत् अवयवषष्ठी। येरुः इत्यत्र तावत् स्थानषष्ठी। अत एव आर्धधातुकस्य आद्यवयवः भवति टित्। आर्धधातुकस्य आद्यवयवः भवति कः इत्युक्ते इट् तावत् इट् टित् आद्यवयवः भवति। एवञ्च यत्र अवयवषष्ठ्यादिः विद्यते तत्र तावत् किं स्थानिवद्भावसूत्रं न प्रवर्तते। यत्र तावत् स्थानषष्ठी अस्ति तत्र स्थानिवद्भावः प्रवर्तते एव इति सारभूतः विषयः। पुनः पठामि। येरुः इत्यादौ स्थानषष्ठीनिर्देशात् आर्धधातुकस्य इट् वलादेः कारयितृ इत्यत्र तावत् आर्धधातुकस्य इति अवयवषष्ठी। अत्र इत्युक्ते कुत्र? अस्मिन् सन्दर्भे येरुः इत्यत्र अत्र षष्ठी तावत् स्थानषष्ठी। स्थानषष्ठीनिर्देशात् तदन्तपरतया पठितवाक्यस्यैव समुदायादेशपरत्वेन। तदन्तपरतया पठितवाक्यम् इत्युक्ते इकारान्तस्य लोड आदेशस्य इकारान्तस्य स्थाने कः? इकारान्तस्य स्थाने उकारः आदेशः भवति वा? उकारान्तः आदेशः भवति इति तत्रापि तादृशान्तत्वं। समुदाय आदेशपरत्वेन आदेशग्रहणसामर्थ्यात्। एवञ्च तर्हि पश्यतु, तत्र स्थानषष्ठी यत्र विद्यते तत्र अन्यः आदेशः एव भवेत्। एवं वक्तव्यम्। इकः इति भवतु। इकः इत्यत्र षष्ठी स्थानषष्ठी इत्युक्ते यण् कः भवेत्? आदेशः एव भवेत्। एवञ्च यण् आदेशः इति कथं ज्ञायते इत्युक्ते षष्ठी स्थानषष्ठी इति निर्णीते तद्भिन्नः तावत् विधेयः आदेशः एव भवेत् इति निश्चेतुं शक्नुमः। पुनः वदामि, तत्र उद्देश्यं विधेयम् इति एतद्वयं विद्यते किल। उद्देश्ये यदि षष्ठी स्थानषष्ठी इति निर्णीतं तर्हि विधेयं किं रूपं भवेत्? आदेशः एव भवेत्। एकत्र यदि निश्चयः तर्हि अन्यत्रापि निश्चयः स्वतः भवेत्। येरुः इत्यत्र येः इति स्थानषष्ठी इति निर्दिष्टं। यदि येः इति इकारः स्थानी तर्हि तद्भिन्नः विधेयः उकारः कथं भवितुमर्हति? आदेशत्वेन एव भवितुमर्हति इति आदेशत्वं सिद्धं। तद्वत् कुत्र नास्ति इत्युक्ते आर्धधातुकस्य इड् वलादेः इत्यत्र आर्धधातुकस्य इति तावत् स्थानषष्ठी नास्ति, अवयवषष्ठी एव। तर्हि तद्भिन्नः कः विधीयते? इट् आगमः विधीयते। यदा तावत् षष्ठी स्थानषष्ठी विद्यते तदानीमेव विधेयः आदेशः एव इति निश्चेतुं शक्नुमः। यदा तावत् षष्ठी अवयवषष्ठी विद्यते तदानीं विधेयः अवयवः इत्येव निश्चेतुं शक्नुमः, न तु आदेशः इति। एवञ्च येरुः इत्यत्र षष्ट्याः स्थानषष्ठीत्वं निर्णीतम् इति कारणात्
तद्भिन्नस्य विधेयस्य आदेशत्वमपि निश्चितमिति कारणात् तादृशसन्दर्भे यद्यपि वाक्यम् अस्माभिः कल्पितं कीदृशं वाक्यम् इकारान्तस्य उकारान्तः इत्येवं इकारान्त उकारान्त इति वाक्यं यद्यपि कल्पितं तथापि तत्र उभयत्र निष्ठं स्थानित्वम् आदेशत्वं च सूत्रतः एव ज्ञातं न तु सर्वथा स्वतः कल्पितं। सूत्रतः कथं ज्ञातम् इत्युक्ते षष्ठीनिर्देशात् स्थानषष्ठीनिर्णयात् स्थानित्वं कस्य इकारान्तस्य इत्युक्ते ति इत्यस्य तस्य इकारान्तत्वस्य स्थानित्वनिर्णयात् तद्भिन्नस्य विधेयस्य उकारान्तस्य आदेशत्वम् एवञ्च तदुभयं सूत्रतः सिद्धम् इति कारणात् तत्र स्थानिवद्भावसञ्चारेण न दोषः इति वदति। येरुः इत्यादौ स्थानषष्ठीनिर्देशात् तदन्तपरतया पठितवाक्यस्यैव समुदायादेशपरत्वेन आदेशग्रहणसामर्थ्यात् तस्य स्थानिवत्सूत्रे ग्रहणेन न दोषः। अनन्तरम् आनुमानिकस्थान्यादेशभावकल्पनेऽपि श्रौतस्थान्यादेशभावत्यागस्य स्थान्यादेशभावस्य न त्यागः इति अतः परस्मिन् इत्यादेः न असङ्गतिः। अत्र पश्यतु येरुः इत्यत्र श्रौतः अपि स्थान्यादेशभावः विद्यते, आनुमानिकः अपि स्थान्यादेशभावः विद्यते। तत्र येः इति षष्ठी स्थानषष्ठी इति कारणात् इकारः एव स्थानी इति कथं निर्णीतं? श्रुत्या निर्णीतम्। अस्य श्रुत्या स्थानित्वं निर्णीतम् इति कारणात् उः उकारस्य तावत् श्रुत्या उकारस्य तावत् आदेशत्वमपि निर्णीतम्। एवञ्च श्रौतस्थान्यादेशभावः अस्ति। आनुमानिकस्थान्यादेशः कयोः इत्युक्ते इकारान्तस्य ति इत्यस्य उकारान्तस्य तु इत्यस्य इति उभयोः आनुमानिकस्थान्यादेशभावः। तत् आनुमानिकस्थान्यादेशभावकल्पनं कृतं तथापि श्रौतस्थान्यादेशभावः न त्यक्तः। कुत्र? येरुः इत्यत्र श्रौतस्थान्यादेशभावः न त्यक्तः इति कारणात् अत्र स्थानिवद्भावसूत्रेण स्थानिवद्भावः भवेदेव इति ज्ञेयम्। आनुमानिकस्थान्यादेशभावकल्पनेऽपि श्रौतस्थान्यादेशभावस्य न त्यागः इति कारणात् अतः परस्मिन् पूर्वविधौ इत्यादेः न असङ्गतिः। सः अन्यः विषयः। एतेन यदागमाः इति परिभाषा स्थानिवत्सूत्रेण गतार्था इति अपास्तम्। केचन एवं चिन्तयन्ति यदागमाः परिभाषायाः फलं स्थानिवदादेशः इति परिभाषायाः फलं च समानम् इति केचन, तथा न इति वदति। तत्र स्थानिवदादेशः इति तावत् यदागमाः यत्र तावत् आदेशाः विधीयन्ते तत्र वस्तुतः किं न भवति? यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति न भवति। तत्र निर्दिश्यमानस्य आदेशाः भवन्ति इत्येव भवति। परन्तु स्थानिवदादेशः नल्विधौ इति सूत्रं तथा न इति यद्यपि उदाहरणार्थम् इतः पूर्वम् अस्माभिः दृष्टं तत्र अडा पा इति विद्यते, तदनन्तरं तावत् अपा इति भवति। इदानीं कः अस्ति? अपा इत्येव अस्ति। अपा इति सूत्रे तावत् पा इत्यस्य पिबादेशः विधीयते। तर्हि पा इत्यनेन अत्र विद्यमानः अपा इति अयं ग्रहीतुं शक्यते वा इति प्रश्नः कृतः। तदानीम् एकः उपायः कथम् इत्युक्ते अत्र पा इति एतत् उद्दिश्य एव अडागमः कृतः। एवञ्च यत्र यत्र सूत्रे पा इति गृह्यते तत्र अडागमसहिता पा इति गृहीतुं शक्यते इति यदागमपरिभाषया भवति। तदानीं किमुक्तं? न निर्दिश्यमानस्य एव आदेशाः भवन्ति इति कारणात् आदेशाः यत्र क्रियन्ते तत्र तावत् किं न भवति? यदागमपरिभाषा सञ्चारः न भवति। यदागमपरिभाषा तावत् आदेशभिन्नविषये एव। कुत्र आदेशभिन्नविषये? प्रणिदापयति इत्यत्र तत्र दाप् इत्यस्य घुसंज्ञा एव आश्रीयते। केवल दा इत्यस्य या घुसंज्ञा सा दाप् इत्यस्य अपि भवति इति तदर्थमेव यदागमपरिभाषा आश्रिता, न तु आदेशकरणार्थम् इति यदागमपरिभाषायाः सञ्चारः। स्थानिवद्भावः तावत् सर्वत्र भवितुमर्हति। तत्र आदेशविषये आदेशाः क्रियन्ते वा तत्रापि स्थानिवद्भावः भवितुमर्हति।
परन्तु एवं रीत्या भेदः स्थानिवद्भावेन यदि अनिष्टं प्राप्नोति तर्हि तस्य दूरीकरणार्थम् अन्यः उपायः इति अन्योन्यं विषयः। एवञ्च यदागमपरिभाषायाः यत् फलं तदेव फलं स्थानिवद्भावस्यापि। एवञ्च स्थानिवद्वादेशो नल्विधौ इति सूत्रस्य फलं सूत्रेण यत् फलं तदेव यदागमपरिभाषया बोध्यते इति कारणात् यदागमपरिभाषा व्यर्था इति केचन उक्तवन्तः। तथा न, किञ्च यदागमपरिभाषा विषये तावत् अस्माभिः आनुमानिकस्थान्यादेशभावः कल्प्यते। अपापा इत्यादौ अस्माभिः विचारितं, परन्तु स्थानिवदादेशः नल्विधौ इति तावत् साक्षात् अष्टाध्यायी बोधितस्थान्यादेशभावविषये प्रवर्तते इति महान् भेदः बहुत्र विद्यते, न तु एकस्मिन् अंशे बहुत्र भेदः विद्यते इति एकमेव प्रमाणम् एकेनैव प्रमाणेन पर्याप्तमिति न वक्तुं शक्यते। एतेन यदागम इति परिभाषा स्थानिवत्सूत्रेण गतार्था इति अपास्तम्। एतत् सर्वं दाधाघ्वदापिति सूत्रे भाष्ये स्पष्टम् इति वदति। संक्षेपेण उक्तं, विस्तरशः वक्तुं शक्यते, परन्तु एतावता समापयामि। श्रीगुरुभ्यो नमः।